अयं मुहूर्तस्सुमुहूर्तमस्तु एतत्समये सूर्यादिनवानां ग्रहाणाम् आनुकूल्यफलसिद्धिरस्तु याः फलिनीर्याफलापुष्पायाश्च पुष्पिणेः बृहस्पतिप्रचोदनस्थानां जन्तकर्मसा फलं मुनार्दफलं वक्रपौत्रप्रवर्धनम् यस्मात् तस्मात् शिवमेत्यात्मशान्तं प्रयच्छ मे फलदानकल्पोक्तसम्पूर्ण सकलफलाभक्तिरस्तु अपवित्रपवित्रो वा सर्वावस्थाङ्गतो वा अस्मरेत् पुण्डरीकाक्षमुदमाप्याख्यन्तरस्तते पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः आजम्यावं केशवाय स्वाहा गोविन्दा विष्णुवदना त्रिकोमना सरिद्राभिषेके समर्पणावदामोदराय महाकृष्णवाद जीवनं दशसादिसा ध्रुवन्ते राजावरणा ध्रुवं देवा बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं दीपाराधनमुहूर्तस्सुमुहूर्तोऽस्तु ॐ पुनः दिव्याभवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दा विष्णुवदना त्रिकोमना सरिद्राभिषेके समर्पणावदामोदराय महाकृष्णवासुदेव एते भूमिभारकाः एतेषां ॐ भूं भवां सुवां महाभावज्ञनः मन्दभावं सत्यं तत्सवितृकरेण्यं भगवो देवस्य धियो यो प्रचोदयात् ॐ आमोद्योतिर्सोमृतं श्री विश्वावसनाम संवत्सरे दक्षिणायने शरदृतौ आश्वेजमासे शुक्लपक्षे अष्टम्यां वासरः सप्तम्यां वासरः हिन्दुवासरे शुभनक्षत्रे शुभयोगे शुभकर्णाय ज्येष्ठायां सुदितो श्रीमान् वक्रः सुब्रह्मण्य सरस्वामिने अत्यन्तमहिमान्विता सिद्ध्यर्थम् काली महालक्ष्मी महासरस्वती दुर्गाद्रिवत्कालिसरिजन्मा देव्यै नमः अत्यन्तमहिमान्विता नवरात्रमहोत्सवाङ्गत्वेन सा अष्टमदिवसे प्रातःकालपूजाङ्गरिषे श्रीमान् गोत्रः कौण्डिन्यगोत्र वेङ्कटाचार्यशर्मानामदे सदर्वत्ने समेतस्य कुटुम्बस्य मातृणास्पदाः पुरुषोपसागरा सर्वे स्नापकपवित्रे प्रयुज्यते हिक्तेर्हिक्येष्वर्जते आपोपायकं सर्वं विश्वा भूतान्याप प्राणापाप पशुवनमाप वर्तमाप सन्द्राणाप विराणाप स्वराणाप स्कन्दारुक्ष्याप वर्त्योतिरुक्ष्याप जरुक्ष्याप सप्तमाप सर्वा देवता आपो भूर्भुवस्वराप ॐ येकेतिमने चे भगवतामरुसरस्वती नर्मदेशपति कावेर्जलयस्मरसरदिङ्कर आयान्त देवता पूजार्मन्दर्दकैकारकाः कलशोदकेन पूजा क्रियार्थे येनाम विक्रियमतु दुर्गेष्मृताः शिवेदिमसेतजन्तः वस्तैषु नामपतिः शुभान्तदासि लक्ष्मीं दानवेदो महाकाली महालक्ष्मी स महासरस्वती दुर्गावतर्वाभ्यो नमः आवाहनं समर्पयामि ताम् आवहजातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विद्येयं स्वं पुरुषाणहं श्रीमहाकाली महालक्ष्मी महासरस्वती श्रीमत्कालभ्यो नमः नवरत्नखचितसिंहासनं समर्पयामि अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपय श्रियं महादेवी दुषतां श्रीमहाकाली महालक्ष्मी महासरस्वती श्रीमत्कालभ्यो नमः पादयोः पाद्यं समर्पयामि अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपे श्रीर्मा देवी दिशतां कांसोऽस्मितां हिरण्यप्राकारामात्रान्दलन्ते तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां यौते श्रियं श्रीमहाकाली महालक्ष्मी महासरस्वती श्रीमत्कालभ्यो नमः हस्तयोर्घ्यं समर्पयामि आदित्यवर्णे तपसोऽधि यातो वनस्पतिस्तव वृक्षोऽथ बिम्बः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या लक्ष्मीः शिरसि स्थापयामि मुखे आचमनं समर्पयामि
शिरसि स्थापयामि आपोष्टामि योगस्थानवर्त्यादसाधना महेरणा इति कृते योगस्योतमोर्धः तस्य भाजे तेहनः उशतैरिव मातरः तस्मारङ्गमाचस्य सन्धते तदिग्रामनापार्श्वं दिष्टारसस्वाजिनः सर्भिनो मुखादरत्प्रणायकं चिदायुत् शुक्रमगत्योत्रसुतेजोषि देवोपसवदात्मनात्मचित्रेण पवित्रेण सूर्यस्य रश्मिभिः भगवतार्ता ॐ कीर्तिमुद्रिं ददात मे अभिवस्त्राः शुभसनान्दते स्वरूपाश्रमत्कामे सर्वदेवताभ्यो नमः वस्त्रयुग्मं समर्पयामि शुद्धिवासामलादेष्टामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्थिञ्च सर्वान्यन्नतमेग्रहात् ॐ यज्ञोपवेतं परमं पवित्रं प्रजापतयस्वाक्यं मरुत्तात् आयुष्यमग्रियं प्रथमं सुप्तं यज्ञोपवेतं बलवस्तुतेजः श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीमत्कविदेवताभ्यो नमः यज्ञोपितान् धारयामि पञ्चकं समर्पयामि गन्धद्वारान्तराधर्षामितपुष्पाङ्गलेशिनीम् ईश्वर्यं सर्वभूतानां तामेव ते श्रियं श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीमत्कविदेवताभ्यो नमः दिव्यश्रीचन्द्रं समर्पयामि मनः ममागोदं वाचः सत्यमसेमहि वसूनां रूपमन्नस्य मयश्रेयश्रियतां यशः महाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीमत्कविदेवताभ्यो नमः आभरणार्थं पुष्पं समर्पयामि कर्तव्येन प्रजा भूतामयि सम्भवकर्तना श्रियं महते मे तुले मातरं पद्ममालिनीं श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीमत्कविदेवताभ्यो नमः पुष्पमालिकान् धारयामि पुष्पैः पूजयामि ॐ भवत्सदेव सुमते नमः श्रद्धाय नमः वाच्य नमः रुचये नमः मृगाय नमः पार्वती नेत्र संभूताय नमः भक्ताकार समुद्यताय नमः स्वाहाय नमः कान्ये नमः कामदाय नमः परारोहाय नमः पद्महस्ताय नमः पद्ममालाय नमः सुताय नमः कामेश्वरी देवताय नमः कमलालयाय नमः कामाक्षिण्ये नमः जलदोषिण्ये नमः ममदाय नमः नमदाय नमः अनघाय नमः असुरताय नमः मृताय नमः दीप्ताय नमः लोकशोकनिवासिन्ये नमः त्रिशूलमुण्डाम्बुजाताय नमः ज्येष्ठा सप्तकसंहिताय नमः कनिष्ठध्वजगीताय नमः मन्दहासाभिहितासनाय नमः विमलाय नमः विष्णुविद्ये नमः विष्णुदाय नमः विष्णुदाय नमः ध्रुवाय नमः शुक्रमालाम्बरधराय नमः सर्वोमद्रप्रवासिन्ये नमः देव्ये नमः हिस्पुण्ये नमः धात्रे नमः सुप्रसन्नाभूत्ये नमः भद्राय नमः ज्योतिन्ये नमः ज्योतिधारिण्ये नमः मत्तामसमधुमन्दितमनाय नमः मधुरेक्षराय नमः सावित्र्ये नमः सुब्रह्मण्ये नमः सुकुन्द्ये नमः सुलोचन्ये नमः सुभासिताय नमः सुस्तोन्ये नमः पौत्रे नमः स्वर्गा पौर्जराय नमः दुष्टधराय नमः दुराचारसमन्ये नमः विद्यगुणगाय नमः वरदाभयस्ताभ्याय नमः प्रणमाभ्यक्षरात्मिकाय नमः गायत्र्ये नमः याहुत्ये नमः सन्ध्याय नमः मंत्रे समायुक्ताय नमः नेत्रे विवर्जिताय नमः सुधासंगम मध्यस्थाय नमः सूर्यमण्डलमध्याय नमः तदेवाहसोनकालाय नमः समस्तलब्धभाय नमः संसारा साक्षात् देवदर्शयामि धूपदीपानन्तरं वरलक्ष्मीं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्सुनः ओम भुगे वनैः कर्पूरे
श्री महाकाली महालक्ष्मी महासरस्वती दुर्गाभ्यां ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं पुष्पार्घ्यं समर्पयामि नमः पार्वतीपते हर हर महादेव लक्ष्मीराष्ट्रस्यामुख्यतया मासमुद्रयामसि नित्यमङ्गलानि भवन्तु महाकाली महालक्ष्मी महासरस्वती स्वरूपात्रिभक्ताभ्यो नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनान्ते पुष्पार्घ्यं समर्पयामि नमः पार्वतीपते रमणाय नमः समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणा ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोर्नमः अन्तःशर्तिभूतेषु गुहायां विश्वमूर्तिषु तं यज्ञस्तं रुद्रस्तं इन्द्रस्तं रुद्रस्तं विष्णुस्तं ब्रह्मस्तं प्रजापतिः तन्तरामः भोज्योतिर्सोमृतं ब्रह्म पूर्ववस्वरोम् ईशानः सर्वविद्यानां ईश्वरस्वरूपाणां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवम् श्री महाकाली महालक्ष्मी महासरस्वती दुर्गाभ्यां नमः वेदोक्तसुवर्णमन्त्रपुष्पं समर्पयामि ॐ यानि कानि पापानि कर्माणि कृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पापो पापकर्मां पापात्मा पापशं भव त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिमा महेश्वरी महेश्वर आत्मवर्तनमस्कारान् समर्पयामि पुरदा दर्शा दृष्ट्या मनसा वत्सा तथा तुभ्याङ्कराभ्यां कर्णाभ्यां प्रणामः अष्टाङ्गमुच्यते इति साष्टाङ्गनमस्कारान् समर्पयामि छत्रमाच्छादयामि च परेणदियामि नृत्यं दर्शयामि गीतं द्रावयामि आन्दोलिकादिसमस्तदेवोपचारान् समर्पयामि समस्तराजोपचारान् समर्पयामि विशेषमजाजनामोऽख्यातपूजक्रियादिषु न्यूनं सम्पूर्णतां यात् श्रद्धो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तेनं महेश्वरि यतोहितं मया देवी परिपूर्णं तदस्तुते अनयाध्यानावाहनादिषोर्धोपचारोपचारभगवान् सर्वात्मकं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपाद्रिमत्कामिदेवता सुप्रीता सुप्रसन्नामृता भवतु एतत्फलं परमेश्वरार्पणमस्तु देवदेवस्तनं दानं तभो